िङ्ग् आफ् विष्णुसहस्रनामं पार्ट् सेवेन् श्लोकं टु भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषसाक्षीक्षेत्रज्ञो शर एव च भूतात्मा वन् हूस् नेचर् इस् प्योर् परमात्मा ही हू इस् अ सुप्रीं वन् आत्मन मुक्तानां आत्म मुक्ता द हाईएस्ट गोल ऑफ द लिबरेटेड वंस अव्यय वन फॉर हूम दर इज नो डी के पुष वन हु अब इन द बॉडी साक्षी वन हु विटनेसेस एवरीथिंग क्षेत्रज्ञो the knower of the body or the field akshara he who is without destruction let's recite this shlokam for 12 times puḍātmā paramātmācya muktānām paramāgadihī avyayapuruṣakṣākṣī śētrajñō śarayevac पूतात्मा परमात्मांच मुक्तानां परमागदिः अव्ययपुरुषाक्षी क्षेत्रज्ञो शरयेव च पूतात्मा परमात्माञ्च मुक्तानां परमागदिः अव्ययपुरुषाक्षी क्षेत्रज्ञो शरयेव च पूतात्मा परमात्मा च मुक्तानां परमागदिः अव्ययपुरुषक्षाक्षी क्षेत्रज्ञो शरयेव च पूतात्मा परमात्माञ्च मुक्तानां परमागदिः अव्ययपुरुषक्षाक्षी क्षेत्रज्ञो शरयेव च पूतात्मा परमात्माञ्च मुक्तानां परमागधिः अव्ययपुरुषाक्षी क्षेत्रज्ञो शरये च भूदात्मा परमात्माञ्च मुक्तानां परमागदिः अव्ययपुरुषक्षाक्षी क्षेत्रज्ञो शरये च उदात्मा परमात्माञ्च मुक्तानां परमागदिः अव्ययपुरुषाक्षी क्षेत्रज्ञो शरये च उदात्मा परमात्मा च मुक्तानां परमागतिः अव्ययप्पुरुषक्षाक्षी क्षेत्रज्ञो शरये च उदात्मा परमात्मा च मुक्तानां परमागदिः अव्ययप्पुरुषक्षाक्षी क्षेत्रज्ञो शरये च उदात्मा परमात्माञ्च मुक्तानां परमागदिः अव्ययपुरुषाक्षी क्षेत्रज्ञो शरये च उदात्मा परमात्माञ्च मुक्तानां परमागदिः अव्ययपुरुषाक्षी क्षेत्रज्ञो शरयेव च